देवैरभिनो निवर्तताम् देवानां सख्यमुपसेदिमा वयं देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वायानि विदाहोमहे वयं भगं मित्रमदितिं दक्षमश्रिधम् अर्यमणं वरुणं सोममश्विना सरस्वतीनः सुभगामयस्करत् तन्नो वातो मयो भुवातु भेषजन्तन्माता पृथिवी तत्पिता द्यौः तद्ग्रावाणः सोमसुतो मयो भुवस्तदश्विना शृणुतं धिष्ण्याजुवम् तमीशानं जगतस्तस्थुषस्पतिं धियं जिन्वमवसे होमहे वयम् पूषा नो यथा वेद सामसद्वृधे रक्षिता पायुरदब्धः स्वस्सये स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नः सार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु वृषादश्वा मरुतः पृश्नीमातरः शुभय्यावानो विदथेषु जग्मयः अग्निजिह्वा मनवः सूरचक्षसो विश्वे नो देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुवांसस्तनूभिर्व्यसेम देवहि कय्यदायो शतमिन्नु शरदो अन्ति देवायत्रानश्चक्राजरसं तनूनाम् पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीरिषदायुर्गन्धोः अदितिर्जौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम् ऋजुनीति नो वरुणो मित्रो नायतु विद्वान् अर्यमा देवैः सजोषाः ते हि वस्वो वसवानास्ते अप्रमूरामहोभिः व्रता रक्षन्ते विश्वाः ते अस्मभ्यं शर्मायं सन्नमृतामर्त्येभ्यः बाधमाना अपद्विषाः विनः पथः सुभिताय चियन्विन्द्रो मरुताः पूषा भगो वन्द्यासः उत नो धियोगो अग्राः पूषन्विष्णवे वयावः कर्ता न स्वस्ति मताः मधुवाताऋतायते मधुक्षरन्ति सिन्धवः माध्वेर्नः सन्तोषधीः मधुनक्तमुतोषसो मधुमत्पार्थिवम्रजाः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमान् सूर्याः माद्धीर्गावो भव
भवन्तु नः शन्नो मित्रः संवरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः जनुषं प्रब्रुवाण इयद्दिवाच ने भवासि मात्वा काचिदभिभाविष्या विदत् मात्वा शेन बुद्वधीन्मासु पर्णो मात्वा विददिषु मान् धीरो अस्ता पित्र्यामनुप्रतिशङ्कनिक्रदत्सु मङ्गलो भद्रवादीव देह अवक्रन्ददक्षिणतो गृहाणां सुमङ्गलो भद्रवादीशकुन्ते मानस्तेन ईशतमाघशं सो बृहद्वदेम विदधे सुवीराः प्रदक्षिणितभिगृह्णन्ति कारवो वजो वदन्तर्तुथा शकुन्तयः उभे वाचौ वदति सामगा इव गायत्रं छत्रैष्टो भञ्जानुराजति उद्गातेव शकुने सामगायसि ब्रह्मपुत्र इव सवनेषु शंससि वृषेव भाजी शिशुमतिरपीत्या सर्वतो नः शकुने भद्रमावद विश्वतो नः शकुने पुण्यमावद आवदंस्त्वं शकुने भद्रमावदतु श्रीमासीनः सुमतिं चिकिद्धिनः यदुत्पतन्वदसि कर्करिर्यथा बृहद्वदेम विदधे सुवीराः भद्रं दक्षिणतो भद्रमुत्तरतो वद भद्रं पुरस्तान्नो वद भद्रं पश्चात् कविञ्जल भद्रं वद पुत्रैर्भद्रं वद गृहेषु च भद्रमस्माकं नो वद भद्रं नो अभयं वद भद्रमधस्सान्नो वद भद्रमुपरिष्टान्नो वद भद्रं भद्रं न आवद भद्रं नः सर्वतो वद असभद्रः पुरस्तान्नः शिवं दक्षिणतः स्कृधि अभयं सततं पश्चात् भद्रमुत्तरतो गृहे यौवनानि महयसि जिज्ञुषामि वदुन्दुभिः शकुन्तकप्रदक्षिणं शतभद्राभिनो वद आवदंस्त्वं शकुने भद्रमावदतु श्रीमासीनः सुमतिं चिकिद्धिनः यदुत्पतन्वदसि कर्करिर्यथा बृहद्वदेम विदधे सुवीराः ऋत्विजो यज्ञमृत्विजो बहुधा बाहुधा ऋत्विजो यज्ञमृत्विजो बहुधा ऋत्विजो बहुधा बाहुधा ऋत्विजो बहुधा कल्पयन्तः कल्पयन्तो बहुधा ऋत्विजो बहुधा कल्पयन्तः बहुधा कल्पयन्तः कल्पयन्तो बहुधा बाहुधा कल्पयन्तः सचेतसः कल्पयन्तो बहुधा बाहुधा कल्पयन्तः सचेतसः कल्पयन्तः सचेतसः
कल्पयन्तः कल्पयन्तः सचेतसो यज्ञं यज्ञं सचेतसः कल्पयन्तः कल्पयन्तः सचेतसो यज्ञं सचेतसो यज्ञं यज्ञं सचेतसः सचेतसो यज्ञमिममिमं यज्ञं सचेतसः सचेतसो यज्ञमिमं चेतसः यज्ञमिममिमं यज्ञं यज्ञमिमं वहन्ति वहन्ति मं यज्ञं यज्ञमिमं वहन्ति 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 ममिमं वहन्ति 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 यो अनुजानो अनुजानो यो यो अनुजानो ब्राह्मणो ब्राह्मणो अनुजानो यो यो अनुजानो ब्राह्मणः अनुजानो ब्राह्मणो ब्राह्मणो अनुजानो अनुजानो ब्राह्मणो युक्तो युक्तो ब्राह्मणो अनुजानो अनुजानो ब्राह्मणो युक्तः ब्राह्मणो युक्तो युक्तो ब्राह्मणो ब्राह्मणो युक्त आसीदासीद्युक्तो ब्राह्मणो ब्राह्मणो युक्त आसीत् युक्त आसीदासीद्युक्तो युक्त आसीत् काकासीत् युक्तो युक्त आसीत् का आसीत् काकासीदासीत् कास्वित् स्वित् कासीदासीत् कास्वित् कास्वित् स्वित् काकास्वित् तत्र तत्र स्वित् काकास्वित् तत्र तत्र स्वित् स्वित् तत्र यजमानस्य यजमानस्य तत्र स्वित् स्वित् तत्र यजमानस्य तत्र यजमानस्य यजमानस्य तत्र तत्र यजमानस्य संवित् संवित् यजमानस्य तत्र तत्र यजमानस्य संवित् यजमानस्य संवित् संवित् यजमानस्य यजमानस्य संवित् संविदिति संवित् एक एवैवैक एक एवाग्निरग्निरेवैक एक एवाग्निः एवाग्निरग्निरेवैवाग्निर्बाहुधा बाहुधाग्निरेवैवाग्निर्बाहुधा अग्निर्बाहुधा बाहुधाग्निरग्निर्बाहुधा समिद्धः समिद्धो बहुधाग्निरग्निर्बाहुधा समिद्धः बहुधा समिद्धः समिद्धो बहुधा बाहुधा समिद्ध एक एकः समिद्धो बहुधा बाहुधा समिद्ध एकाः समिद्ध एकः समिद्धः समिद्ध एकः सूर्यः सूर्य एकः समिद्धः समिद्ध एकः सूर्याः समिद्ध इति संविद्धः सूर्यः सूर्य एकः सूर्यो विश्वं विश्वं सूर्य एकः सूर्यो विश्वम् सूर्यो विश्वं विश्वं सूर्यः सूर्यो विश्वमन्वनु विश्वं सूर्यः सूर्यो विश्वमनु विश्वमन्वनु विश्वं विश्वमनु प्रभूतः प्रभूतो नु विश्वं विश्वमनु प्रभूतः अनुप्रभूतः प्रभूतोऽन्वनुः प्रभूतः प्रभूत इति प्रभूतः एकैवैवैकैकैवोषा उषा एवैकैकैवोषाः एवोषा उषा एवैवोषा सर्वं सर्वमुषा एवैवोषा सर्वम् उषा सर्वं सर्वमुषा उषा सर्व विविसर्वमुषा उषा सर्वमिदं सर्वमिदमिदं सर्वं सर्वमिदं विभि इदं सर्वं सर्वमिदं वेदं विभि इदमिदं विभाति भाति
इदमिदं विभाति भाति विविभात्येकमेकं भाति विविभात्येकम् भात्येकमेकं भाति भात्येकं वै वा एकं भाति भात्येकं वै एकं वै वा एकमेकं वा इदमिदं वा एकमेकं वा इदं वा इदमिदं वै वा इदं विभि इदं वै वा इदं वे इदं विभि इदमिदं विबभूव बभूवभि इदमिदं विबभूव बभूव विबभूव सर्वं सर्वं बभूव विबभूव सर्वं बभूव सर्वं सर्वं बभूव बभूव सर्वं सर्वमिति सर्वं ज्योतिष्मन्तं केतुमन्तं त्रिचक्रं सुखं रथं सुषदं भूरिवारं चित्रामाखायस्य योगे धिजज्ञे भुवे अतिरिक्तं विबध्यै त्यक्तेन पुञ्जीथामागृधः कस्य स्विद्धनम् एवेह कर्माणि एवं त्वयि नान्यथेतोऽस्ति न कर्म लिप्यते नरे असुर्यानामते लोका अन्धेन तमसावृता तगस्ते प्रेत्याभिगच्छन्ति ये के चात्महनो जनोः जते गम्मनसोदवीयो नैनद्देवा आप्नुवन् पूर्वमर्षत् तद्धावातोऽन्यानत्येति तिष्ठत्तस्मिन्नपो मातरिष्वा दधाति तदेजति तन्नेजति तद्दूरे तद्वन्तिके तदन्तरस्य सर्वस्य तद् सर्वस्यास्य बाह्यतः यस्तु सर्वाणि भूतान्यात्मन्नेवानुपश्यति सर्वभूतेषु चात्मानन्ततो न विजुगुप्सते यस्मिन् सर्वाणि भूतान्यात्मैवाभूद्विजानतः तत्र को मोहः कः शोक एकत्वमनुपश्यतः सपर्यगाच्छुक्रमकायमौरणमस्नाविरग्गे शुद्धमपापविद्धम् कविर्मनीषी परिभूस्वयंभूर्याथा तथ्यतोऽर्थान् व्यदधाच्छाश्वतीभ्यः समाभ्यः अन्धन्तमः प्रविशन्ति ये विद्यामुपासते ततो भूय इव ते तमो य विद्यायाग्रताः अन्यदेवाहुर्विद्ययान्यदाकुरविद्यया इति शुश्रुमधीराणायेनस्तद्विचचक्षिरे विद्याञ्च विद्याञ्च यस्तद्वेदो भयज्ञ सः
अविद्यया मृत्युं तीर्त्वा विद्ययामृतमश्नुते बन्धन्तमः प्रविशन्ति ये सम्भूतिमुपासते ततो भूय इव ते तमो य उसम्भूत्याग्रताः अन्यदेवाहुः सम्भवादन्यदाहुरसम्भवात् इति शुश्रुमधीराणायेनस्तद्विचचक्षिरे सम्भूतिं च विनाशं च यस्तद्वेदो भयग्रसः विनाशेन मृत्युं तीर्त्वा सम्भूत्यामृतमश्नुते हिरण्मयेन पात्रेण सत्यस्यापि हितं मुखम् तत्त्वं पूषन्नपावृणु सत्यधर्माय दृष्टये पूषन्ने कर्षेदमसूर्यप्राजापत्यं यो हरस्मिन् समूहतेजो यत्ते रूपं कल्याणतमन्तत्ते पश्यामि योऽसावसौ पुरुषः सोऽहमस्मि वायुरनीलममृतमथेदं भस्मान्तःशरीरम् ॐ क्रतो स्मर कृतज्ञ स्मर क्रतो स्मर कृतज्ञ स्मर अग्नेय सुपथाराये अस्मान् विश्वानि देवभयुनानि विद्वान् युयोध्यस्मज्जुहुराणमेनो भूयिष्ठान्ते नम उक्तिं विधेम मैत्रत्सदस्मै नरो नरोऽस्मै श्रत्सदस्मै नरः अस्मै नरो नरोऽस्मा अस्मै नरो वचसे वचसे नरोऽस्मा अस्मै नरो वचसे नरो वचसे वचसे नरो नरो वचसे दधातन वचसे नरो नरो वचसे दधातन वचसे दधातन दधातन वचसे वचसे दधातन यद्यद्दधातन वचसे वचसे दधातन यत् दधातन यद्यद्दधातन दधातन यदाशीर्दाशीर्दा यद्दधातन दधातन यदाशीर्दा यदा आशीर्दाशीर्दा यद्यदा आशीर्दा दम्पति दम्पति आशीर्दा यद्यदा आशीर्दा दम्पति आशीर्दा दम्पति दम्पति आशीर्दाशीर्दा दम्पति वामं वामं दम्पति आशीर्दाशीर्दा दम्पति वामम् आशीर्देत्या आशीः दा दम्पति वामं वामं दम्पति दम्पति वाममश्नुतो स्नुतो वामं दम्पति दम्पति वाममश्नुतः दम्पति इति दम्पति वाममश्नुतो स्नुतो वामं वाममश्नुतः अश्नुत इत्यश्नुतः पुमान् पुत्रः पुत्रः पुमान् पुमान् पुत्रो जायते जायते पुत्रः पुमान् पुमान् पुत्रो जायते पुत्रो जायते जायते पुत्रः पुत्रो जायते विन्दते विन्दते जायते पुत्रः पुत्रो जायते विन्दते जायते विन्दते
विन्दते जायते जायते विन्दते वसु वसु विन्दते जायते जायते विन्दते वसु विन्दते वसु वसु विन्दते विन्दते वस्वधा धवसु विन्दते विन्दते वस्वधा वस्वधा धवसु वस्वधा विश्वाहा विश्वाहा धवसु वस्वधा विश्वाहा अधा विश्वाहा विश्वाहा धाधा विश्वाहा रपो रपो विश्वाहा धाधा विश्वाहा रपः विश्वाहा रपो रपो विश्वाहा विश्वाहा रपये धतये धते रपो विश्वाहा रपये धते रप धत एधते रपो रप एधते गृहे गृह एधते रपो रप एधते गृहे धते गृहे गृहये धते धते गृहे गृह इति गृहे अरे सर्वस्य कामाय सर्वं प्रियं भवत्यात्मनस्तु कामाय सर्वं प्रियं भवत्यात्मा वा अरे द्रष्टव्य श्रोतव्यो मन्तव्यो निदिध्यासितव्यो मैत्रेय्यात्मनि खल्वरे दृष्टे श्रुते मते विज्ञात इदग् सर्वं विदितम् ब्रह्मतं परादाद्योऽन्यत्रात्मनो ब्रह्मवेदक्षत्रं तं परादाद्योऽन्यत्रात्मनः क्षत्रं वेदलोकास्तं परादुर्यो यत्रात्मनो लोकान् वेददेवास्तं परादुर्यो यत्रात्मनो देवान् वेदवेदास्तं परादुर्यो यत्रात्मनो वेदान् वेदभूतानि तं परादुर्यो यत्रात्मनो भूतानि वेद सर्वं तं परादाद्यो यत्रात्मनः सर्वं वेदेदं ब्रह्मेदं क्षत्रमिमे लोका इमे देवा इमे वेदा इमानि भूतानि सर्वं यदयमात्मा स यथा दुन्दुभेर्हन्यमानस्य न बाह्या शब्दान् शक्नुयात् ग्रहणाय दुन्दुभेस्तु ग्रहणेन दुन्दुभ्याघातस्य वा शब्दो गृहीतः स यथा शङ्खस्य ध्मायमानस्य न बाह्या शब्दान् शक्नुयात् ग्रहणाय शङ्खस्य तु ग्रहणेन शङ्खध्वस्य वा शब्दो गृहीतः स यथा वाद्यमानायेन बाह्यान् शब्दान् शक्नुयात् ग्रहणाय वीणायै तु ग्रहणेन वीणावादस्य वा शब्दो गृहीतः स यथा द्रैधाग्नेरभ्याहितस्य पृथक् धूमा विनिश्चरन्त्येवं अरेस्य महतो भूतस्य निःश्वसितमेतद्यदृग्वेदो यजुर्वेदः सामवेदोऽथर्वाङ्गिरस इतिहासः पुराणं विद्या उपनिषदः श्लोकाः सूत्राण्यनुव्याख्यानानि व्याख्यानानीष्टगेहुतमाशितम् यञ्च लोकः परश्च लोकः सर्वाणि च भूतानि यस्यैवैतानि सर्वाणि निःश्वसितानि ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवा
नश्यते ॐ शान्ति शान्ति शान्तिः हरिः ॐ இப்போ ரொம்ப நாங்கள் ஜாஸ்தி நாய் எழுதுன்னு சொல்லிவிட்டோம். இதுக்கோ சொன்னோம்னாங்க நம்ம ராஜசாஸ்திர வைத்தியஸ்ரீ ராஜசாஸ்திர உபாதி ஜெயமானத்தினால 10 நிமிடம் கூட இருக்கிற சந்தோஷத்தினால சொல்லிவிட்டோம். எல்லாருக்கும் ஆசீர்வாதம் சேமம் நன்னா இருக்கணும். தம்பதிகள் ஆயிரங்காலம் நன்னா இருக்கணும். यान्यसि देवानामसि यान्यसि देवानामस्यसि देवानामग्नेयान्यग्नेयानि देवानामस्यसि देवानामग्नेयानि देवानामग्नेयान्यग्नेयानि देवानामग्नेयान्यस्य ज्ञेयानि देवानामग्नेयान्यसि ज्ञेयान्यसि वायोरस्य ज्ञेयान्यसि वायोः ज्ञेयानीत्यग्ने यानि वायोरस्य वायोर्यानि यानि वायोरस्य वायोर्यानि वायोर्यानि यानि वायोर्यान्यस्य यानि वायोर्यान्यसि यान्यसि देवानामसि यान्यसि देवानामस्यसि देवानां वायो यानि देवानामस्यसि देवानां यो यानि देवानां वायो यानि देवानां वायो यान्यस्य वायो यानि देवानां वायो यान्यसि वायो यान्यस्य वायो यानि वायो यान्यस्यन्तरिक्षस्यान्तरिक्षस्यासि वायो यानि वायो यस्यन्तरिक्षस्य यानीति वायो यानि अस्यन्तरिक्षस्यान्तरिक्षस्यास्यन्तरिक्षस्य यानि यान्यन्तरिक्षस्यास्यन्तरिक्षस्य यानि अन्तरिक्षस्य यानि यान्यन्तरिक्षस्यान्तरिक्षस्य यान्यस्य यान्यन्तरिक्षस्यान्तरिक्षस्य यान्यसि यान्यस्य यानि यान्यसि देवानामसि यानि यान्यसि देवानामस्यसि देवानामन्तरिक्षयान्यन्तरिक्षयानि देवानामस्यसि देवानामन्तरिक्षयानि देवानामन्तरिक्षयान्यन्तरिक्षयानि देवानामन्तरिक्षयान्यस्यन्तरिक्षयानि देवानामन्तरिक्षयान्यसि अन्तरिक्षयान्यस्यन्तरिक्षयान्यन्तरिक्षमन्तरिक्षमस्यन्तरिक्षयान्यस्यन्तरिक्षयानि
यानि अन्तरिक्षमन्तरिक्षमस्य स्यन्तरिक्षमस्य स्यन्तरिक्षमस्य स्यन्तरिक्षमसे अन्तरिक्षमस्य स्यन्तरिक्षमन्तरिक्षमस्यन्तरिक्षायान्तरिक्षायास्यन्तरिक्षमन्तरिक्षमस्यन्तरिक्षाया
यशोदां यशोदां त्वा ज्योतिषे ज्योतिषे त्वा यशोदा यशोदां यशोदां त्वा यशोदां त्वा यशोदां त्वा यशोदां त्वा यशोदां त्वा यशोदां यशोदां त्वा यशसि यशसि त्वा यशोदां यशोदां त्वा यशसि यशोदामिति यशः यशसि यशसि त्वा यशसि तेजोदां तेजोदां यशसि त्वा यशसि तेजोदां यशसि तेजोदां तेजोदां यशसि यशसि तेजोदां त्वा तेजोदां यशसि यशसि तेजोदां तेजोदां त्वा तेजोदां तेजोदां त्वा तेजसि तेजसि त्वा तेजोदां तेजोदां त्वा तेजसि तेजोदामिति तेजः तेजसि तेजसि त्वा तेजसि पयोदां पयोदां तेजसि त्वा तेजसि पयोदां तेजसि पयोदां पयोदां तेजसि तेजसि पयोदां त्वा पयोदां तेजसि तेजसि पयोदां पयोदां त्वा पयोदां पयोदां त्वा पयसि पयसि त्वा पयोदां पयोदां त्वा पयसि पयोदामिति पयः पयसि पयसि त्वा पयसि वच्छोदां वच्छोदां पयसि त्वा पयसि वच्छोदां पयसि वच्छोदां वच्छोदां पयसि पयसि वच्छोदां त्वा वच्छोदां पयसि पयसि वच्छोदां वच्छोदां त्वा वच्छोदां वच्छोदां त्वा वर्चसि वर्चसि त्वा वच्छोदां वच्छोदां त्वा वर्चसि वच्छोदामिति वचः वर्चसि वर्चसि त्वा वर्चसि द्रविणोदां द्रविणोदा वर्चसि त्वा वर्चसि द्रविणोदा वर्चसि द्रविणोदा द्रविणोदा वर्चसि वर्चसि द्रविणोदा त्वा द्रविणोदा वर्चसि वर्चसि द्रविणोदा विनोदां त्वा द्रविणोदां द्रविणोदां त्वा द्रविणे द्रविणे त्वा द्रविणोदां द्रविणोदां त्वा द्रविणे द्रविणोदामिति द्रविणः द्रविणे द्रविणे त्वा द्रविणे साधयामि साधयामि द्रविणे त्वा द्रविणे साधयामि द्रविणे साधयामि साधयामि द्रविणे द्रविणे साधयामि तेन तेन साधयामि द्रविणे द्रविणे साधयामि तेन साधयामि तेन तेन साधयामि साधयामि तेन ऋषिणा ऋषिणा तेन साधयामि साधयामि तेन ऋषिणा तेन ऋषिणा तेन तेन ऋषिणा तेन तेन ऋषिणा तेन तेन ऋषिणा तेन ऋषिणा तेन तेन ऋषिणा ऋषिणा तेन ब्रह्मणा ब्रह्मणा तेन ऋषिणा ऋषिणा तेन ब्रह्मणा तेन ब्रह्मणा ब्रह्मणा तेन तेन ब्रह्मणा तया तया ब्रह्मणा तेन तेन ब्रह्मणा तया ब्रह्मणा तया तया ब्रह्मणा ब्रह्मणा तया देवतया देवतया तया ब्रह्मणा ब्रह्मणा तया देवतया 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 तया तया देवतया गिरस्वदङ्गिरस्वत् देवतया तया तया देवतया गिरस्वत् देवतया गिरस्वदङ्गिरस्वत् देवतया देवतया गिरस्वत् ध्रुवा ध्रुवाङ्गिरस्वत् देवतया देवतया गिरस्वत् ध्रुवा गिरस्वद्ध्रुवा ध्रुवा गिरस्वदङ्गिरस्वत् ध्रुवा सीद सीद ध्रुवा गिरस्वदङ्गिरस्वद्ध्रुवा सीद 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 ध्रुवा ध्रुवा सीद सीदेति सीद मरिवस्कृत् मरिवस्कृतसि भूयस्कृत् भूयस्कृतसि मरिवस्कृत् भूयः कृते मरिवस्कृत् मरिवस्कृतस्य शिवरिवस्कृतस्य शिवरिवस्कृतस्य शिवरिवस्कृतसि वस्कृतस्य शिवरिवस्कृत्वरिवस्कृतसि प्राची प्राच्य शिवरिवस्कृत्वरिवस्कृतसि प्राची वस्कृतिति वरिमः कृते प्राची प्राच्य
प्राच्यस्यसि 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 प्राच्यसि प्राच्यस्यसि प्राची प्राच्यस्योर्ध्वोर्ध्वासि प्राची प्राच्यस्योर्ध्वा ऊर्ध्वास्यस्योर्ध्वास्यस्योर्ध्वास्यस्योर्ध्वासि ऊर्ध्वास्यस्योर्ध्वोर्ध्वास्यन्तरिक्षसदन्तरिक्षसदस्योर्ध्वोर्ध्वास्यन्तरिक्षसत् स्यन्तरिक्षसदन्तरिक्षसदस्यस्यन्तरिक्षसदस्यस्यन्तरिक्षसदस्यन्तरिक्षसदसि अन्तरिक्षसदस्यन्तरिक्षसदस्यन्तरिक्षेऽन्तरिक्षसदन्तरिक्षसदस्यन्तरिक्षे सदित्यन्तरिक्ष सुषदशिष्येन सत् शिष्येन सत्स्येन सदस्य शिष्येन सदस्य शिष्येन सदस्य शिष्येन सदसि सदस्य शिष्येन सच्छेन सदसि कृद्धसत्कृद्धसदशिष्येन सच्छेन सदसि कृद्धसत्स्येन सदिष्येन सद कृद्धसत्कृद्धसदस्यसि कृद्धसदस्यसि कृद्धसदस्यसि कृद्धसदसि कृद्धसद्गृद्धसदसि सुपर्णसत्सुपर्णसदसि कृद्धसद्गृद्धसदसि सुपर्णसत् कृद्धा सुपर्णसत्सुपर्णसदस्यसि सुपर्णसदस्यसि सुपर्णसदस्यसि सुपर्णसदसि सुपर्णसदस्यसि सुपर्णसत्सुपर्णसदसि नाकसन्नाकसदसि सुपर्णसत्सुपर्णसदसि नाकसत् सुपर्णसदिति सुपर्ण सद नाकसदस्यसि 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 नाकसदसि नाकसन्नाकसदसि पृथिव्या असि नाकसन्नाकसदसि पृथिव्याः नाकसदिति नाकसत् पृथिव्या अस्यसि पृथिव्या स्वात्मा पृथिव्या अस्यसि पृथिव्या पृथिव्यास्त्वा पृथिव्यास्त्वात्रिविने त्रिविने त्वा पृथिव्यास्त्रिविने द्रविणे साधयामि द्रविणे साधयामि त्रिविने साधयामि त्रिविने साधयामि तरिक्षस्यान्तरिक्षस्य साधयामि त्रिविने साधयामि अन्तरिक्षस्यान्तरिक्षस्य साधयामि अन्तरिक्षस्य त्वान्तरिक्षस्य साधयामि अन्तरिक्षस्य अन्तरिक्षस्य त्वान्तरिक्षस्यान्तरिक्षस्य त्रिविने त्वान्तरिक्षस्यान्तरिक्षस्य त्रिविने द्रविणे साधयामि द्रविणे साधयामि त्रिविने साधयामि दिवो दिवः साधयामि त्रिविने साधयामि दिवः दिवो दिवः साधयामि दिवस्त्वात् दिवः साधयामि दिवस्त्वा दिवो दिवस्त्वा त्रिविने त्वा दिवो दिवस्त्वाः त्रिविने द्रविणे साधयामि द्रविणे साधयामि त्रिविने साधयामि दिशां साधयामि त्रिविने साधयामि दिशाकं साधयामि दिशान्त्वा साधयामि दिशान्त्वा दिशा त्रिविने त्वा दिशा त्वाः त्रिविने द्रविणे साधयामि
साधयामि साधयामि द्रविणे त्वा द्रविणे साधयामि द्रविणे साधयामि साधयामि द्रविणे द्रविणे साधयामि द्रविणोद द्रविणोद साधयामि द्रविणे द्रविणे साधयामि द्रविणोद साधयामि द्रविणोदान् द्रविणोदागं साधयामि साधयामि द्रविणोदान् त्वा द्रविणोदागं साधयामि साधयामि द्रविणोदान् त्वा द्रविणोद द्रविणोद द्रविणे द्रविणे द्रविणोद द्रविणोद द्रविणे द्रविणोदामिति द्रविणः द्रविणे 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 साधयामि साधयामि द्रविणे द्रविणे साधयामि द्रविणे साधयामि साधयामि द्रविणे द्रविणे साधयामि प्राणं प्राणकं साधयामि द्रविणे द्रविणे साधयामि प्राण साधयामि प्राणं प्राणकं साधयामि साधयामि प्राणं मे मे प्राणकं साधयामि साधयामि प्राणं मे प्राणं प्राणं मे पाहि पाहि मे प्राणं प्राणं मे पाहि प्राणमिति पाहि पाहि मे पाह्यपानमपानं पाहि मे पाह्यपान पाक्यपानमपानं पाक्यपाक्यपानं मे अपानं पाक्यपाक्यपानं मे पानं मे अपानमपानं मे पाहि पाहि मे अपानमपानं मे पाहि अपानमित्यपान पाहि पाहि मे पाहि ज्ञानं ज्ञानं पाहि मे पाहि ज्ञान पाहि ज्ञानं ज्ञानं पाहि पाहि ज्ञानं मे ज्ञानं पाहि पाहि ज्ञानं मे ज्ञानं मे ज्ञानं ज्ञानं मे पाहि पाहि मे ज्ञानं ज्ञानं मे पाहि ज्ञानमिति वे पाहि पाहि मे पाह्यायुरायुः पाहि मे पाह्यायुः पाक्यायुरायुः पाहि पाक्यायुर्मे महायुः पाहि पाक्यायुर्मे आयुर्मे महायुरायुर्मे पाहि पाहि महायुरायुर्मे पाहि मे पाहि मे पाहि विश्वायुर्विश्वायुः पाहि मे पाहि विश्वायुः विश्वायुः पाहि पाहि विश्वायुर्मे विश्वायुः पाहि पाहि विश्वायुर्मे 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 पाहि पाहि मे विश्वायुर्मे पाहि विश्वायुरिति विश्वा आयुः मे पाहि मे पाहि सत्वायुः पाहि मे पाहि सत्वायुः सर्वायुः पाहि पाहि सर्वायुर्मे सर्वायुः पाहि पाहि सर्वायुर्मे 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 पाहि पाहि मे सर्वायुर्मे पाहि सर्वायुरिति सर्वा आयुः मे पाहि मे भाग्यग्ने पाहि मे भाग्यग्ने यद्यदग्ने पाहि पाह्यग्ने यते अग्ने यद्यदग्ने यत्ते ते यदग्ने यत्ते यद्यते परं परं ते यद्यते परं ते परं परं ते परं हृद् परं ते परं हृत् हृद् परं परगं हृन्नाम नाम हृत् परं परगं हृन्नाम हृन्नाम नाम हृद्नाम तौ नाम हृद्नाम तौ नाम तावा तौ नाम तावा तौ तावेघे ज्ञातौ तावेघे सगं समिष्ये समिघे गसगं प्रभावहे रभावहे समिघे गसगं प्रभावहे सगं प्रभावहे पाञ्चजन्येषु प्रभावहे सगं प्रभावहे पाञ्चजन्येषु भावहे पाञ्चजन्येषु रभावहे पाञ्चजन्येष्वप्यपि पाञ्चजन्येषु रभावहे पाञ्चजन्येष्वपि पाञ्चजन्येष्वप्येभ्यपि पाञ्चजन्येषु
पञ्च जन्येषु Ayava eva eva ayava yava yava ayava eva ayava eva eva ayava ayava eva uma uma eva ayava ayava eva uma eva uma uma eva eva uma sabda sabda uma eva eva uma sabda शब्द उमा उमा शब्द सगर सगर शब्द उमा उमा शब्द सगरः सगर सगर शब्द शब्द सगर सुमेक सुमेक सगर शब्द शब्द सगर सुमेकः सुमेक सुमेक सगर सगर सुमेकः सुमेक इति सुमेकः विश्वायुरसि सर्वायुरसि सर्वमायुरसि इतो वातो मनोजवाः यतः क्षरन्ति सिन्धवः आसाः आसागं रुचा हरे